Please like and subscribe to Nisha's Classics and press the bell icon. ॐ अस्य श्रीलक्ष्मीनृसिंहहृदयमहामन्त्रस्य प्रह्लादऋषिः श्रीलक्ष्मीनृसिंहो देवता अनुष्टुप्छन्दः मम इप्सितार्थसिद्ध्यर्थे पाठे विनियोगः। अथ करन्यास। ॐ लक्ष्मीनृसिंहाय अङ्गुष्ठाभ्यां नमः। ॐ वज्रनखाय तर्जनीभ्यां नमः। ॐ महारूपाय मध्यमाभ्यां नमः। ॐ सर्वतोमुखाय अनामिकाभ्यां नमः। ॐ भीषणाय कनिष्ठिकाभ्यां नमः। ॐ वीराय करतलकरपृष्ठाभ्यां नमः। अथ हृदयन्यास। ॐ श्रीलक्ष्मीनृसिंहाय हृदयाय नमः। ॐ वज्रनखाय शिरसे स्वाहा। ॐ महारूपाय शिखायै वषट्। ॐ सर्वतोमुखाय कवचाय हुम्। ॐ भीषणाय नेत्रत्रयाय वौषट्। ॐ वीराय अस्त्राय फट्। अथ ध्यानम्। ॐ सत्यं ज्ञानेन्द्रियसुखं क्षीराम्भोनिधिमध्यगं योगारूढं प्रसन्नास्यं नानाभरणभूषितं महाचक्रं महाविष्णुं त्रिनेत्रं च पिनाकिनं श्वेताहिवासं श्वेताङ्गं सूर्यचन्द्रादिपार्श्वगम् श्रीनृसिंहं सदा ध्यायेत् कोटिसूर्यसमप्रभम्। अथ मन्त्र। ॐ नमो भगवते नरसिंहाय देवाय नमः। अथ हृदयस्तोत्रम्। श्रीनृसिंह परब्रह्म श्रीनृसिंह परशिवः नृसिंहः परमो विष्णु नृसिंहः सर्वदेवता। नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयोरैक्यं शक्तिप्रोक्तं यः पश्यति स पश्यति। नृसिंहदेव जायन्ते लोकास्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च। नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये। नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं। नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्तादयया युक्ता सर्वभूतसमेक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते। महात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः। नृसिंहो जगतां हेतु बहिर्यायावलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः। वासुदेवो मयातीतो नारायणसमप्रभ निर्मलो निरहङ्कारो निर्माल्यो यो निरञ्जनः। सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः। चराचरस्वरूपी च चराचरनियामकः सर्वेश्वर सर्वकर्ता सर्वात्मा सर्वगोचरः। नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः। केचिन्मूढा वदन्त्येवम् अवतारमनीश्वरम्। नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद्भवेत्। सर्वं नृसिंह एवेति सङ्ग्रहात्मा सुदुर्लभः। नारसिंहः परं दैवं नारसिंहो जगद्गुरुः। नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओङ्कारेभ्यश्च पूतात्मा ओङ्कारैकप्रबोधितः। ओङ्कारो मन्त्रराजश्च लोके मोक्षप्रदायकः। नृसिंहभक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापैः प्रमुच्यते। सकारो जीववाची स्यादिकारः परमेश्वरः। हकाराकारयोरैक्यं महावाक्यं ततो भवेत्। ओङ्कारजाप्रेतमुक्तिः काशां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ। श्रीरामतापनीयस्य गोपालस्यापि तापिनः
नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे। नृसिंहो भगवान्माता श्रीनृसिंह पिता मम। नृसिंहो मम पुत्रश्च नरकात्रायते यतः। सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च। यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। षण्णवत्यश्च करणी यावती तृप्तिरिष्यते। पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मीनृसिंहस्य भक्तिमात्रावगोचरम्। सर्वाणि तर्कमीमांसाशास्त्राणि परिहाय वै नृसिंहस्मरणान् लोके तारकं भवतारकम्। अपार भवाराब्धौ सततं पततां नृणां। नृसिंहमन्त्रराजोऽयं नाविको भाषते बुधे। यमपाशेन बद्धानां पङ्गुं वै तिष्ठतां नृणां। नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः। भवसर्पेण दंष्ट्राणां विवेकगतचेतसां। नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते। अज्ञानतमसा नृणामन्धवद्भ्रान्तचक्षुषां। नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः। तापत्रयाग्निदग्धानां छायासंश्रयमिच्छतां। नृसिंहमन्त्रराजश्च भक्तमानसपञ्जरं। नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम्। वेदान्तवनमध्यस्था हरिणी मृगयिष्यते। नृसिंहनीलमेघस्य सन्दर्शनविशेषतः। मयूरा भक्तिमन्तश्च नृत्यन्ती प्रीतिपूर्वकम्। अन्यत्र निर्गता बाला मातरं परिलोकय। यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात्। श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता। मदीयबुद्धिवनिता नटिनृत्यति सुन्दरी। श्रीमन्नृसिंहपादाब्ज मधु पीत्वा मदोन्मदः। मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवम्। श्रीमन्नृसिंहपादाब्ज रेणुं विधिसुभक्षणम्। मदीयचित्तहंसोऽयं मनोवश्यं न याति मे। श्रीनृसिंहं पितामह्यं माता च नरकेसरी। वर्तते ता भुवौ नित्यं रौवहं परियामि वै। सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम। अहो भाग्यं नारसिंहो गतिर्मम। श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा। वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे। नृसिंहतुष्टो भक्तोऽयं भुक्तिमुक्ति प्रयच्छति। नृसिंहहृदयं यस्तु पठेन्नित्यं समाहितः। नृसिंहत्वं समाप्नोति नृसिंह सम्प्रसीदति। त्रिसन्ध्यं यः पठेन्नित्यं मन्दवारे विशेषतः। राजद्वारे सभास्थाने सर्वत्र विजयी भवेत्। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं। यः लोके शुभान् कामान् परत्र च पराङ्गितम्। इति श्रीभविष्योत्तरपुराणे प्रह्लादकथितं श्रीलक्ष्मीनृसिंहहृदयस्तोत्रं सम्पूर्णम्।